హాయ్ అండి అందరికీ. మేమైతే గణపయ్య దగ్గర కుంకుమ పూజ కూర్చున్నాము మేమందరము. ఈరోజైతే మేము కుంకుమ పూజ చేస్తున్నాము. మీ సైడ్ ఎలా చేసుకుంటారో కామెంట్ చేసి చెప్పండి. మేమైతే ఇలా చేసుకుంటాము. ప్రతి సంవత్సరం మేము ఇలానే ఫ్రైడే మంచి రోజు చూసుకొని కుంకుమ పూజ అయితే చేసుకుంటాము. గణపతి నవరాత్రుల్లో మేమైతే ఎవ్రీ ఇయర్ ఇలానే చేస్తాము. మరి మీరు ఎలా చేసుకుంటారో కామెంట్ చేసి చెప్పండి. विश्वप्रिये विद्यमानोऽनुकूले तत्पादपत्नी सन्नतत्स्व व्यासापद्मासनस्ताभिकटिमत्पुत्रायताक्षी गम्भीरावर्तनाभितो शुभ्रोऽस्तु तरीया लक्ष्मी दिव्यैर्गजिन्देवनिशैस्ताभिताहेमकुम्भैः नित्यं साप्नोस्तामृहे सर्वमङ्गलयुक्ता लक्ष्मीं क्षीरसमुद्रायतनयां श्रीरङ्गरामेश्वरीं दासीभूतसमस्तदेवनितां लोकगिरीपाङ्कुरां श्रीमन्मन्दकाक्षलुब्ध्वा ब्रह्मेन्द्रगङ्गाधरां त्वां जलगुरुं सर्जां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वंशासन्नां सर्वदा वाराङ्गजोपासं कालान्ति कालान्त्री कमलाक्षिणी सेविता ताम्बूलपूरि तामुकिदारिणी कुसुमप्रभा मृगाक्षी मोहिनी मुख्यमुदा निमुद्रूपिणी नित्युक्ता भक्तिनी ऋणिकेश्वरी माध्वासनालभ्य महाप्रलयसाक्षिणी पराशक्तिः परानिष्टपञ्चानकरूपिणी मद्वनारसमुद्रमद्गवनरूपिणी महाकलश नीलयाम्रा रामदुलता महानियदयामूर्ति महा साम्राज्यशालिनी आत्मविद्या महाविद्या श्री विद्युत्कामसेविता श्री शूरविद्यतिकुटकामकोटिका कड़क्षंकरी मुदकमलाकोटि सेविता चिरस्का चिन्नधनप्रभा हृदयस्थ विप्रगतिको नान्ददीप्ता दाक्षायणी नित्यान्तित क्षिग्नविनाशिनी धरान्दुल दीर्घाक्षरा सोजुमुखी गुरुमुखी गुणनिधि को माता को जन्मो देवेश दण्डनिधि तथा राकशरूपिणी पतिमन्मुक्त राकन्दतिनि मण्डलपूजिता कलात्मिका कलानाद काव्य लाभ विनोदिनी सजामान रमवानि सव्य रक्षण सेविता आदिशक्ति रमयत्म परम मापावना सुधि अनेक कोटि ब्रह्माण्डाचल नीति विग्रह लिंगारि केवलामुख्य कैवल्यपदायिनी त्रिपुरा।